प्रधानमंत्री नरेंद्र मोदी नवराष्ट्रीय शिक्षा नीतेः कार्यान्वयनस्य समीक्षां कृतवान्। एषः हाइब्रिड इति मिश्रित शिक्षा प्रणाल्याः स्वीकरणे सविशेषं बलं दत्तवान्। नियमित कक्षासु तथा ऑनलाइन इति अंतर्जाल कक्षासु च संतुलन स्थापनस्य आवश्यकता विषये बलं दत्तवान् मोदी। राष्ट्रपतिः रामनाथ कोविंदः अद्य नागपुरे भारतीय प्रबंधन संस्थानस्य विस्तारितस्थायी परिसरस्य करिष्यति उद्घाटनं। केंद्रीय मंत्रिणो नितिन गडकरी धर्मेन्द्र प्रधानश्च उपस्थास्यतः। वर्षस्य प्रथमचक्रवातस्य आसनी इत्यस्य बंगालखातेः उपरि सन्निधानस्य संभावना। बंगालखातेः दक्षिण-पूर्वमध्ये गहनः अवसादः एतस्य चक्रवातस्य विरचनार्थं तीव्रीभूतः। अग्रे मध्यखातेः उपरि भीषण चक्रवातस्य उत्पत्तेः संभावना अस्ति। भाजपा नेत्री तेजिंदर पाल सिंह बग्गा इत्येतस्मै पंजाब हरियाणयोः उच्च न्यायालयतः शैथिल्यं। मोहाली न्यायालयस्य अरेस्ट वारंट इति निगडनादेशं विरुध्य जाते वादश्रवणे उच्च न्यायालयेन बग्गायाः निगडनं मई 10 यावत् स्थगितम्। उत्तराखंड राज्ये बद्रीनाथ धाम्नः कपाटम् उद्घाटितम्। बद्रीनाथ धाम्नि भूरि संख्यायां श्रद्धालवः मंदिरे सन्ति पूजार्चना पराः। यूक्रेन देशस्य राष्ट्रपतिः जेलेन्स्की उक्तवान् यत् अज़ोवस्टल संयंत्रतः 300 जनाः सुरक्षिताः। यूक्रेन देशीय सैन्यबलेन खार्किव क्षेत्रे स्वचालितानि हॉवित्ज़र इत्याख्यानि आग्नेयास्त्राणि प्रहितानि। अभिवादये, अहमस्मि सुनीलः जोशी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। राष्ट्रपतिः रामनाथ कोविंदः अद्य नागपुरे भारतीय प्रबंधन संस्थानस्य विस्तारित स्थायी परिसरस्य करिष्यति उद्घाटनं। केंद्रीय मंत्रिणो नितिन गडकरी धर्मेन्द्र प्रधानश्च उपस्थास्यतः। साकम् एव महाराष्ट्रस्य राज्यपालः भगत सिंह कोश्यारी अपि अस्मिन् कार्यक्रमे सम्मिलितः भविष्यति। वर्षस्य प्रथमचक्रवातस्य आसनी इत्यस्य बंगालखातेः उपरि सन्निधानस्य संभावना। बंगालखातेः दक्षिण-पूर्वमध्ये गहनः अवसादः एतस्य चक्रवातस्य विरचनार्थं तीव्रीभूतः। अग्रे मध्यखातेः उपरि भीषण चक्रवातस्य उत्पत्तेः संभावना अस्ति। सायं यावत् बंगाल IMD इति ऋतुविज्ञान विभागेन धीवराः सञ्चेतनापूर्वकं समुद्रगमनात् निषेधिताः सन्ति। भाजपा नेत्री तेजिंदर पाल सिंह बग्गा इत्येतस्मै पंजाब हरियाणयोः उच्च न्यायालयतः शैथिल्यं। मोहाली न्यायालयस्य अरेस्ट वारंट इति निगडनादेशं विरुध्य जाते वादश्रवणे उच्च न्यायालयेन बग्गायाः निगडनं मई 10 यावत् स्थगितम्। प्रधानमंत्री नरेंद्र मोदी हाइब्रिड इति मिश्रित शिक्षा प्रणाल्याः स्वीकरणे सविशेषं बलं दत्तवान्। एषः विद्यालयीय बालकान् प्रौद्योगिक्याः अत्यधिको भारात् रक्षितुं नियमित कक्षासु तथा ऑनलाइन इति अंतर्जाल कक्षासु च संतुलन स्थापनस्य आवश्यकता विषये बलं प्रदत्तवान्। नवदिल्ल्यां श्रीमोदी नवराष्ट्रीय शिक्षा नीतेः कार्यान्वयनस्य समीक्षां कृतवान्। समीक्षोपवेशने मोदीवर्यः राष्ट्रीय पाठ्यक्रम स्वरूप सज्जता प्रगति विषये अवगति कारितः।
एतस्मिन् समीक्षोपवेशने एषः परामर्शः प्रदत्तः यत् आंगनवाड़ी इति शिक्षाकेन्द्राणां विवरणं विद्यालयानां विवरणैः साकम् एकीकृतं करणीयम्। प्रौद्योगिक्याः सहायतया विद्यालयेषु बालकानां स्वास्थ्यपरीक्षणम् अपि भवतु। प्रधानमन्त्री परामर्शं दत्तवान् यत् विज्ञान प्रयोगशालायुतैः माध्यमिकविद्यालयैः निजक्षेत्रस्य कृषकैः साकं सम्पर्कं कृत्वा मृदा परीक्षण विधाभिः अपि छात्राः योजनीयाः, येन मृदायाः गुणवत्ताविषये जागरूकता विकसिता भवेत्। कोरोना संक्रमण कारणेन जातानां मृत्यूनां विषये WHO इति विश्व स्वास्थ्य संघटनस्य विवरणे सर्वकारेण निजपक्षः स्पष्टीकृतः। अत्रान्तरे केन्द्रीय स्वास्थ्य मन्त्री मनसुख मंडाविया गुजरातस्य केवडिया मध्ये परिषदः उपवेशने प्रस्तावं प्रस्तूय उक्तवान् यत् विश्व स्वास्थ्य संघटनस्य कोविड मृत्यु अनुमान परिमितौ विश्वासं नैव कुर्मः। देश के हेल्थ सेक्टर का फ्यूचरिस्टिक प्लान आने वाले 25 साल में देश के हेल्थ सेक्टर को हमें कौन सी दिशा में ले जाना है, इस विषय पर चिंतन हुआ। उसमें एफोर्डेबल एंड एक्सेसिबल हेल्थ केयर देश में कैसे हो, सेंट्रल एंड स्टेट कोऑर्डिनेशन कैसे बढ़े, देश में कोविड महामारी आई, ऐसी कोई महामारी भविष्य में आए तो उसका सामना करने के लिए देश का हेल्थ इंफ्रास्ट्रक्चर कैसा होना चाहिए। केंद्रीय वित्त मंत्री निर्मला सीतारामन उक्तवती यत् 21-22-2023 वित्तीये वर्षे भारतेन प्रतिमासं 26 लक्षमिताः नूतनाः डीमेट इत्याख्याः अंशधन विपणिलेखाः उद्घाटिताः सन्ति, यद्धि तत्पूर्वं वर्षे 14 लक्षमिताः प्रतिमासम् आसन्। एषा उक्तवती यत् अनेन सूच्यते यत् युव निवेशकेषु आर्थिक संकट सहनस्य सामर्थ्यं समेधते। NSDL इत्यस्य रजत जयंती समारोहं संबोधयन्ती केंद्रीय मंत्री उक्तवती यत् येन प्रकारेण फिनटेक समवायः निजक्षमतां वित्तीय समावेशनं च दर्शयति तत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः दूरदर्शितायाः कारणेन चरमस्थाने वर्तते, येन भाजपा भारते कार्यभार संभालनस्य पश्चात् PM जनधन योजना प्रारब्धा आसीत्। केंद्रीय मंत्री निवेशकानां मध्ये जागरूकता प्रसारणस्य उद्देश्येन मार्केट का एकलव्य इति कार्यक्रमम् अपि प्रारब्धवती। Indian retail investor has shown. The numbers were well worth repeating, and I would certainly like to put that forward before you. Probably you are very well aware of it, but I am surprised that in 2019-20, number which was probably only 7 lakh new demat accounts per month in 2019-20, which in 2021 became 14 lakh per month. There will be some change in the number mildly, but which in 21-22 has touched 26 lakh per month. 26 lakh new demat accounts per month in 21-22. राष्ट्रपतिः रामनाथ कोविंदः एतस्य मासस्य 15 दिनाङ्कतः 21 दिनाङ्कपर्यन्तं कैरिबियाई देशानां जमैका, सेंट विंसेंट ग्रेनाडाइन्स इत्येतेषां राजकीययात्रायां गमिष्यति। एषा यात्रा कस्यापि भारतीय राष्ट्राध्यक्षस्य एतेषां देशानां प्रथमा यात्रा भविष्यति। राष्ट्रपतिः निज यात्रायाः प्रथमे चरणे मई मासस्य 15 तः मई 18 पर्यन्तं जमैका देशे स्थास्यति। यात्रायाः अवसरे एषः निज समकक्षेण जमैका देशस्य गवर्नर जनरल सर पैट्रिक एलन इत्येतेन साकं प्रतिनिधिमण्डलस्तरस्य वार्ता करिष्यति। उत्तराखंड राज्ये बद्रीनाथ धाम्नः कपाटम् उद्घाटितम्। बद्रीनाथ धाम्नि भूरि संख्यायां श्रद्धालवः मन्दिरे सन्ति पूजार्चना पराः।
उत्तराखण्डे केदारनाथ धाम्नः कपाटं ह्यः प्रभाते उद्घाटितम्। मुख्यमंत्री पुष्कर सिंह धामनी एतस्मिन् अवसरे तत्र उपस्थितः आसीत्। बद्रीनाथ धाम्नः कपाटद्वारम् अद्य उद्घाटितानि सन्ति। एतस्य मासस्य तृतीये दिनाङ्के अक्षय तृतीयायाः अवसरे गंगोत्री यमुनोत्री मन्दिराणां कपाटोद्घाटनेन साकं चतुर्धाम यात्रायाः शुभारम्भः जातः अस्ति। एतस्मिन् वर्षे भूरि संख्याकाः तीर्थयात्रिणः चतुर्धाम यात्रायां सम्मिलिताः भविष्यन्ति। 1929-2000 अनन्तरम् एतत् प्रथमरूपेण कोरोना प्रतिबन्धं विना एषा तीर्थयात्रा प्रारब्धास्ति। संसदः अधिनियमेन संस्थापिताः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयः, केन्द्रीय संस्कृत विश्वविद्यालयः, राष्ट्रीय संस्कृत विश्वविद्यालयः इति संस्थात्रयं राजधान्याम् उत्कर्ष महोत्सवम् आमानयति। एषमः प्रथमः अवसरः अस्ति यदा संस्कृतभाषायाः त्रयाणां केन्द्रीय विश्वविद्यालयानां संयुक्त तत्त्वावधाने एषः महोत्सवः राष्ट्रीय संगोष्ठीरूपेण आयोज्यते। अस्य महोत्सवस्य आतिथेयः नवदिल्लीस्थ केन्द्रीय संस्कृत विश्वविद्यालयः अस्ति। महोत्सवस्य उद्घाटनं राज्यसभा सांसदेन भारतीय जनता पार्टी इति दलस्य अध्यक्षेण जगत्प्रकाश नड्डा वर्येण कृतम्। महोत्सवे अस्मिन् संस्कृत विमर्शः, संस्कृत वार्ता इति शोधपत्रस्य वार्तापत्रस्य च विमोचनम् अपि गणमान्यैः विहितम्। उत्कर्ष महोत्सवे विशिष्टातिथिरूपेण नालन्दा विश्वविद्यालयस्य कुलाधिपतिः डॉक्टर विजय भट्करः, सारस्वतातिथिरूपेण प्रधानमन्त्रिणः आर्थिक परामर्श परिषदः अध्यक्षः विवेक देवरायश्च उपस्थितौ आस्ताम्। ज्ञान, विज्ञान, अर्थ, मैथमेटिक्स सबकी उत्पत्ति और जननी की जो बीज है वह संस्कृत है और संस्कृत के माध्यम से। इसलिए संस्कृत सिर्फ भाषा नहीं है, संस्कृत विभिन्न आयामों को आगे बढ़ाने का रास्ता है। और जो हमारा गोल्डन ट्रेजर, जो हमारा पुरातन ज्ञान है, उसको संजो के रखने वाली भाषा है तो वो संस्कृत है। और उसको प्रतिपादित करते हुए आगे जनता तक पहुँचे, इसका जो आप सब ने एक सफल प्रयास किया है, उसके लिए मैं आप सबको बधाई देता हूं और अगले 2 दिनों में आप इस कार्य को आगे बढ़ाएंगे। दिल्ल्यां ह्यः तया नामकं संस्कृत चलचित्रम् एकं दर्शकैः अतितरां प्रशंसितम्। तया इत्यस्य चलचित्रस्य निर्देशकः डॉक्टर जी प्रभा चलचित्रम् इदं यौनात्याचारं विरुध्य नार्याः विद्रोहदर्शनार्थं प्रस्तुतवान्। डॉक्टर जी प्रभा इत्यस्य इदं द्वितीयं संस्कृतचलचित्रम् अस्ति यत्र सामाजिककुरीतीनाम् उद्घाटनं प्रबलतया अस्ति विहितम्। इंडिया हैबिटेट सेंटर इत्यत्र हैबिटेट इंटरनेशनल फिल्म फेस्टिवल इत्यस्मिन् प्रदर्शितस्य तया इति संस्कृतचलचित्रस्य दर्शनानन्तरम् इदं संस्कृतचलचित्रं दर्शकैः बहुधा प्रशंसितम्। तया इति चलचित्रं मम द्वितीयं चलचित्रं। प्रथमः इष्टिः इति। अस्मिन् चलचित्रे स्त्रीणां स्वातन्त्र्यविषयम् एव कल्पितं। तदपि सामूह्यविषयम् अधिकृत्य संस्कृतभाषायां विरलं चलचित्रम् अस्ति। तया इति संस्कृतचलचित्रम् एकं उत्कृष्टं सन्देशम् अस्मान् ददाति। तस्य चित्रणमपि अतीव सुन्दरमस्ति एवं केरळाप्रदेशस्य सौन्दर्यमपि चित्रे द्रष्टुं शक्यते। This film has been an incredible watch. Firstly, because it has been made in a Sanskrit and there has been a dearth of movies in Sanskrit, and the concept and the boldness that the director used, those were incredible. I can watch it at any time and it was really inspiring for me as a Sanskrit student to watch it and to be encouraged to promote Sanskrit films. Taya, being a wonderful art movie, has wonderfully amazingly underlined the aspect and the situation of women in the periodic times. It has given a
great message that how women were exploited and how their intelligence helped them to reconcile themselves. संस्कृत जगति प्रसिद्धस्य परिव्राजकस्य स्वामी परमानंद तीर्थवर्यस्य सान्निध्ये सद्य एव श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयेन योगतन्त्रागम इति शास्त्राणां प्रसाराय एका राष्ट्रीय संगोष्ठी आयोजिता। तंत्रागम शास्त्राणां पुनः संरक्षणार्थं तच्छास्त्रेषु वैज्ञानिकम् अनुसन्धानं संवर्धयितुम् एतेषां शास्त्राणां पाण्डुलिपि प्रकाशनार्थं च तंत्रागम शास्त्र कोविदैः चर्चां सम्पाद्य स्वकीय शोधपत्राणि अपि राष्ट्रियां संगोष्ठ्याम् अस्यां प्रस्तुतानि। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलम भूयात्।